गणेशाय नमः, श्री गुरुमाणिकाय नमः। ॐ अस्य श्री माणिकसहस्रनामस्तोत्र महामंत्रस्य भगवान् नरसिंह ऋषिः श्री माणिक प्रभुर्देवता अनुष्टुप् छन्दः दत्तो दिगंबरो देव इति बीजम् बया देवी सुतसृष्टेति शक्तिः अवधूतश्च ओंकार इति हृदयम् चतुर्मुखश्चक्रधर इति कीलकम् शार्ङ्गी शक्री शस्त्रधर इत्यस्त्रम् गोविन्दो गोपतिर्गोप्ता इति कवचम् भक्तकार्यकल्पद्रुम इति परमो मन्त्रः श्रीमाणिक प्रभु प्रीत्यर्थे जपे विनियोगः ॐ दत्तो दिगंबरो देवेति अंगुष्टाभ्यां नमः बया देवी सुतसृष्टेति तर्जनीभ्यां नमः अवधूतश्च ओंकार इति मध्यमाभ्यां नमः चतुर्मुखश्चक्रधर इति अनामिकाभ्यां नमः शार्ङ्गी शक्री शस्त्रधर इति कनिष्ठिकाभ्यां नमः गोविन्दो गोपतिर्गोप्तेति करतलकरपृष्ठाभ्यां नमः दत्तो दिगंबरो देवेति हृदयाय नमः बया देवी सुतसृष्टेति शिरसे स्वाहा अवधूतश्च ओंकार इति शिखायै वषट् चतुर्मुखश्चक्रधर इति कवचाय हुं शार्ङ्गी शक्री शस्त्रधर इति नेत्रत्रयाय वौषट् गोविन्दो गोपतिर्गोप्तेति अस्त्राय भट् अथ ध्यानम् अणोरणीयान् महतो महीयान् नाकस्य पृष्ठे भुवनस्य मध्ये एवं विधायात्रिसुताय दत्त माणिकरूपाय सदा नमामि पर्यङ्गस्थं सुरेशं भवभयहरणं सर्वलोकैकवन्द्यं विश्वाधारं परेशं सुगगनसदृशं गौरवर्णं शुभांगं योगींद्रं योगिवंद्यं निखिलभयहरं सर्वलोकैकपालं दत्तं नानास्वरूपं हरिहरशरणं धीमहि माणिकाख्यम् ऋतवाकृषिनामकः लुप्तधर्मोद्धारकश्च लोतारिवरसंभवः एकाक्षरस्त्वेकमात्रश्च ऐहिकामुष्मिकप्रदः ओषधीशस्तु औषधेशस्त्वम् अहकारस्वरूपकः कर्मकारी कर्मधारी कर्मजित् कर्मनाशकः कपालधारी कालेश काञ्चीनाथ कलानिधिः कञ्जनेत्र कञ्जमाली कञ्जज कमलालयः कर्माध्यक्ष कञ्जकर कञ्जारी सदृशाननः
कोशात्मक कोपहीन कांतारस्थ कृपाकरः कंजवक्त्र कंजपाद कंजनाभि किरीटवान् कंजाघ्रि कंजजपति कज्जलांचित लोचनः कर्ता कारयिता कार्यं कारणं कामपूरकः कार्यकारी कार्यनाशक कार्यदृक् कार्यपालकः कष्टनाशक कष्टदश्च कष्टकष्टविदारकः काष्ठरूपक काष्ठभवक काष्ठधारी च कामदः कायहीनो कायदश्च कार्यकारणकारणम् कामिनी नायक कामी कामारिक कामरूपदृक् कलिनाशक कलाप्रद क्रव्यादगणभञ्जकः कृष्णो कालो कामजयो कुमति ध्वंसकारकः कुबेरो कुन्दरदनु कूटस्थो कूर्मरूपदृक् कंजधारी कोपहारी कुस्तो कर्मो कौपीनवान् हस्तखेशकरूपश्च खबडिखगवाहनः खड्गधारी खलारिश्च खवर्णखलसूदनः खेचर खेचरध्वंसी खचरभ्रातृपालकः खचरेश खण्डधर खशिरखण्डकारकः खण्डकारी खण्डयिता खण्डवान् खण्डनायकः खाद्यखादयिता खेदखेदहारी च खेदवान् खेटक खेटकधरः खगनायकपूजितः खादिभूतोद्भवकरो खाण्डवारण्यभक्षकः गजाननो गणाध्यक्षो गन्धर्वो गणपो गणः गन्धो गन्धकरो गन्धी गन्धमादनपूजितः गणिकोद्धारको गीशो गजमर्दनवाहनः गानं गतिप्रदो गेयो गानकारी गयाप्रियः गणनाथो गदाधारी गमागमनवर्जितः गतिप्रियो गबीजस्थो गणनाकारको गुरुः गुप्तो गुहास्थितो गौणो गुरुभूपो गुणप्रियः गणेशो गोपतिश्चैव गुणदो गुणनायकः गर्विष्ठो गर्वहीनश्च गर्वदो गर्वनाशकः गोविन्दो गोपति गोप्ता गोस्वामी गोपवल्लभः गोपीनाथो गोपसुतो गोपालो गोपनायकः घोटायनश्च घटको घटनम् घटनप्रियः घोटकवाहनः
घोषस्थो घोषकारी च घननीरो घनद्युतिः घनप्रियो घनेशेषो घनदो घननाशनः चन्द्रश्चकोरश्चतुरश्चतकश्चक्रधारकः चातुर्वल्यविहीनश्च चञ्चलश्चपलश्चलः चालकश्चलकश्चाल्यश्चञ्चलासदृशप्रभः चम्पकाभश्चतुर्भालश्चतुश्शृङ्गश्चतुर्भुजः चन्द्रावतंसश्च वनः चावच्युतपदप्रदः चन्द्राननश्च्युतगतिश्चारुचक्षुश्च चापवान् चारुनेत्रश्चारुवक्त्रश्चारुभुक्चारुभाषणः चक्ररूपश्चक्रधरश्चतुर्यूढश्चराचरः चिन्तामणिश्चक्रपाणिश्चिरञ्जीवी चतुर्मुखः श्वेता छत्रभूतां छत्रेशः छत्रवान् छत्रदायकः छत्री छन्नश्छद्मवांश्च छद्मच्छद्मविनाशकः जयो जेता जगन्नाथो जपो जप्तिश्च जापकः जयप्रदो जगद्व्यापी जयवान् जयदायकः जशरूपो झणत्कारो झञ्झामारुतवेगवान् झल्लरे वाद्यकुशलो न्यभुजश्चन्यरूपकः टङ्कभेदकरष्टङ्कः टङ्कभाणसमायुतः टङ्कीगणसमायुक्तः टङ्कनीयगुणाश्रयः ठटशब्दनिनादकः डुण्डुमारहणो डिम्बो डामरीतन्त्रकारकः डिण्डीरवाद्यकारी च डमड्डमरुवादकः डुङ्घी विघ्नेशजनको ढीलीगणसमायुतः ढक्कावाद्यकरोणाख्यो निजानन्दप्रकाशकः नित्यज्ञानी निरुपमो निशापतिर्नर्मदायकः नियामको नियमनं नियमो नियमप्रियः नमको नमनं नम्यो नारसिंहश्च नामवान् निरालम्बस्वरूपी च नुतवृन्दप्रियप्रदः त्रिपतस्त्रितयस्तन्त्रः तुरीयस्तरुणारुणः त्रिविक्रमस्त्रिपापघ्नः तुरीयपददायकः तमोगुणश्च तरुणः तापसस्तपनप्रियः त्रिकालज्ञानसम्पन्नः त्रिविद्यैश्च त्रिलोचनः त्रिशक्तिनाथस्त्रिगुणः त्रिपुरारिस्त्र्यम्बकः तिमिङ्गिलगिलस्तीव्रः त्रितापकरणस्तरुः तन्त्रमन्त्रविशेषज्ञः तनुमध्यस्त्रिविष्टपः त्रैविध्यतापहरणः त्रिसन्ध्यश्च त्रयी तनुः तोषश्च तोषदस्तोषी तोषवान् तोषदायकः ताटङ्की चतुषाराभस्तुलसी मञ्जरीप्रियः
तन्तुजालसमायुक्तः तारः रावलिप्रियः। तारकोत्रिसुतस्त्राता त्रिशङ्कुसुतपूजितः तलोदरश्च तापघ्नः ताटङ्कप्रियवादनः। त्रिसुपर्णस्त्रिवर्गश्च त्रिकालज्ञानदायकः तृप्तिदस्तर्पणस्तृप्तः तापसस्तुम्बरुस्तुतः साक्ष्यस्तस्त्रिगुणातीतः त्रिभङ्गललिताकृतिः थान्तस्थाशब्दकारी च थातस्थानदायकः। दोषहादोषहीनश्च दोषघ्नो दीनवत्सलः दामोदरो दापकश्च दयनीयो दयार्दितः। दत्तो दिगम्बरो देवो दायको देवपालकः देवहूतिसुतो दूरो दारिद्र्यभयनाशकः। दामोदरप्रियो दीप्तो दिग्वासादिग्विमोहकः दण्डकारण्यदेशस्थो दण्डी देवप्रपूजितः। दण्डवान् दण्डधारी च दण्डो दण्डप्रदायकः दयाकारी दयालुश्च दीपको दीप्ततेजवान्। दत्तात्रेयो दयावांश्च देवी नाथो दयानिधिः दस्युहादानवारिश्च दानदो दानदायकः। दक्षो दक्षान्तकर्ता च देवदानवसंस्तुतः देववन्द्यो देवरूपो दधिक्षीरादिभक्षकः। देवदेवो देवपालो दैत्यघ्नो दैत्यपालकः धात्रीप्रियो धनुर्धारी धारदो धनदायकः। धान्यदो धर्मशीलश्च धनुर्वेदविशारदः धनाध्यक्षो धृतिर्धर्ता धर्मराजप्रियो ध्रुवः। धनुर्धरो धृतपदो धर्मशास्त्रप्रकाशकः धुरन्धरो धूर्जटी च धूम्रकेशो धृतव्रतः। नन्दो नन्दात्मजो नन्दी नन्दनेशो नदीपतिः नारदो नायको नेता नित्यानन्दकरोऽनुतः। नृत्यप्रियो नृनाथश्च नरसिंहाग्रजो नरः नारायणप्रियो नित्यो निर्मलो निश्चलो निधिः। निराधारो निरातङ्को नित्यसिद्धो निरञ्जनः नादबिन्दुकलातीतो नादबिन्दुकलायुतः। नागाधिपो नरपतिः नामातीतो निरामयः नरकक्लेशशमनो नारायणपदप्रदः। निःसङ्गो निरवध्यश्च निःसन्देहो निराकृतिः
ज्ञानज्योतिसमायुक्तो निदिदो निर्मलात्मकः नवसूत्रधरो नादि निरुपद्रवकारकः नदीजो नवरत्नाढ्यो नैमिषक्षेत्रवासकृत् नवनीतप्रियो नीरो नीलजीभूतनिस्वनः नवजाम्बूनदप्रख्यो नवपङ्कजलोचनः नीलदस्तो नदीरूपो नीलग्रीवो नदीपतिः नामावलिसमायुक्तो निजानन्दप्रदायकः परमागदकारकः
पोषिताखिलमिष्टपृग पापहारी पञ्चशिखः पन्नगेश्वरतल्पगः पुण्डरीकपुरावासः पुण्डरीकसमाननः पृथुजङ्गः पृथुभुजः पृथुपादपृथूदरः प्रवालधारी पिङ्गाक्षः पितृभक्तप्रकोपितः प्रसवपुष्टितपुण्यः प्राक्स्थितप्रणवाकृतिः पञ्चवर्णप्रार्थितश्च परेशपरमासनः पञ्चरत्नसमायुक्तः पञ्चेन्द्रियनियामकः पुत्रदश्च परं ज्योतिः परप्रीतप्रपालकः पारङ्गतः परेशेषः पाकशासनपूजितः पुण्यप्रदः पारदाता परमार्थैकगोचरः प्रवालोष्टश्च प्रबलः प्राणवान् पल्लवाधरः फलदो फल्गुरूपश्च फलगस्तफलप्रदः फणीन्द्रभोगशयनः फणामण्डलमण्डितः बन्दीजनस्तुतो बोधो बडिशक्नो बलिप्रियः भया देवी सुतो बिम्बो बलदेवो बलप्रियः बलवान् बोधको बालो बन्धुककुसुमप्रियः बलभद्रप्रियो बौधो बलघ्नो बुद्धिसंस्थितः बृहस्पतिस्तुतो ब्रह्मा बाणासुरविनाशकः बलवांश्च विलाहारो विलावासो बहुदगः बहुनेत्रो बहुपदो बहुकर्णो बहुश्रवाः बहुबाहुयुतो बीजरूपको बहुरूपवान् बिन्दुनादकलातीतो बिन्दुनादसमन्वितः बद्धगोधाङ्गुलित्राणो वदज्ञाश्रमवासकृते बुद्धिदाता बहुस्कन्दो बृहद्रूपो बृहत्कटिः बन्दिप्रियो बहुनतो बलिष्ठो बहुविक्रमः बद्धपद्मासनासीनो बिल्ववृक्षतलस्थितः बोधिद्रुमनिजावासो बहिस्थो बिन्दुरूपकृति बुधो बाणासनधरो बाणजालविदारकः ब्रह्माण्डबहिरन्तस्थो ब्रह्मकङ्कणसूत्रवान् भ्रुकुटिस्थो भ्रामयिता भ्रमो भ्रमविनाशकः भीतितो भासको भेषो भवनाशो भयप्रदः भक्तकार्यकल्पतरुः
भूपेश भूरिदानर भवः भीषणकरो भावकृद्भवहारकः भद्रकाली भुजङ्गाक्षो भारती भरताशयः भैरवो भयदो भानुः भूतिदो भूतिनायकः योगासनो योगगम्यो योगो योग
यौवनो युद्ध मध्यस्थो यमुनायको यम योगधारी योग युक्त यक्षराज प्रपोषक यज्ञो याग विधानज्ञो यदुवंश समुद्भव यकारादि हकारान्तो याजको यज्ञरूपधृत् योगीशो योगनिरतो यातु धान विनाशकः रुक्मिणीशो रमाकान्तो रङ्गनाघोरसाधिपः रुद्रो रुद्रप्रियो रामो रामपूज्यो रतिप्रियः रुद्राक्षाभरणो रूपो रोगघ्नो रोगनाशकः रेवती नायको राजा रोहिणी तनयो रविः राकेशो रूपसम्पन्नो रत्नसिंहासनस्थितः रक्तमाल्याम्बरधरो रक्तचन्दनचर्चितः राजहंससमारूढो रत्नावलिविराजितः रमणीयो मुनिश्रेष्ठो राजराजो रमावरः रुरुचर्मपरिधानो रथस्थो रत्नमाल्यवान् रोगेशो रोगशमनो राघवो रोमहर्षणः रघुपतिः रावणच्छेदकारकः रुक्मरत्नपरिच्छिन्नो रथवान् रत्नभूषणः लज्जाधिदैवतो लोलो लम्पटो लिङ्गधारकः लक्ष्मीनाथो लुप्तविशो लोकेशो लोकविश्रुतः लक्षो लम्बोदरपिता लालितो लोकधारकः वरदो वन्दितो विद्यो वैष्णवो विमलाकृतिः विश्वं विष्णुर्वशकारो विश्वेशो विश्वपालकः विश्वतिद्व्योमवाग्नि वारिभूमिस्वरूपकः वीरः विरजो वन्द्यो वरदाता विलासकृत् विनतो व्योममध्यस्थो वारिजासनसंस्थितः वारणो वेणुहस्तश्च वीतिहोत्री विरूपवान् वायुमण्डलमध्यस्थो विष्णुरूपो विधिप्रियः विष्णुपुत्रो विष्णुपिता विशालाक्षश्च वामनः वामदेवो वराहश्च वज्रवान् वसुदायकः विषभक्षो विषधरो विश्वेश्वरो विशारदः विषघ्नो वासुदेवश्च वसुदेवो विषार्दनः वेदो वेदकरो विप्रो विहङ्गस्थो विधिर्विराट् वेदाक्षरपरीताङ्गो
वाजपेय फलप्रदः वासवो वाक्प्रजननो वैकुण्ठनिलयो वरः वासवप्रियो वर्मधरो वाल्मीकपरसेवितः शक्तिवल्लभः शोभावांश्च शिवाकारः शिवसुतशोभनशुभः शोणशुभाशयशुभ्रः शरसन्धानकारकः शङ्खचक्रशतानन्दः शरज्योत्स्नशुभाननः शरभशूलवाञ्छुद्रः शम्बरघ्नशुकप्रियः श्रीमान् श्रीशश्रीपतिश्च श्रीयुक्तश्रमनाशकः श्रीकरश्रीधरश्रेष्ठः श्रवदघ्नश्रमार्दनः श्रेयस्करश्रीनिवासः श्रीदश्रद्धाप्रियश्रव श्रवणश्रावकश्राव्यः श्रवणारिसमुद्भवः शुभश्चैव हि शुम्भग्रह शम्बरारिशुभप्रदः श्रीमांश्च श्रीधरानन्दः श्रवणानन्दकारकः सर्वात्मकः सर्वरीशः षड्जेता षड्ऋतुप्रियः षडाधारैकनिलयः षण्मुखप्रियकारकः षडङ्गरूपः सुमतिः सुरासुरगमस्कृतः सङ्कर्षणः सदाधारः सर्वमङ्गलकारकः सामगानप्रियः सूक्ष्मः सावित्रः सोमसम्भवः सर्वावासः सदानन्दः संस्तुतः सागराम्बरः सर्वैश्वर्यप्रियसिद्धः साधुबन्धुपरायणः क्षत्रियध्वंसी क्षेत्र क्षत्रिय
कारकः क्षीरोदधि सुपूजितः क्षीरार्णव निवासिनः क्षीराभिषेक स्निग्धांगः क्षपाकर विभूषणः नेयात्मकः